शांति शांति शांति। ओम श्री गुरुभ्यो नमः। हरि ओम ईशाना सर्वविद्यानां ईशनः सर्वभूतानां ब्रह्माधिपतये ब्रह्मास्मै सदा शिवं पुरुषाय विद्महे महादेवाय धीमहि तन्नो दन्ती प्रचोदयात्। मुगस्ते गन्धस्थो कपिलाः दरिकन्निकाः लम्बोदरायाः विग्रायाः विघ्नराजायाः विनायकायाः धूमकेतायाः गणक्षायाः बालचन्द्रायाः शोभकरणायाः एडम्बायाः महागणाधिपतये नमो नमः। एकदन्ताय विद्महे वक्रतुण्डाय नमः तन्नो दन्ती प्रचोदयात्। ओम शांति शांति शांति। निकर्षर समायुने काले वृक्षवाहने इंद्रायाय सलत्सुरैरे अग्निरुण्डानि नमः। वायोश्वर निकर्षणः संवत्सरवने नित्याश्वेतनास्तमाः। ओम शांति शांति शांति। रोगलानिमनन्दनं दीर्घवार्वीक्षणः सर्गनिरेक्तवत्कमदगरे शरणं विनालं दलितकन्या